My name is Archana Moli. I am studying in 7th grade in Sri Sai Shardhan Ketaram Today I am going to chant Bhagavad Gita, 5th chapter, 10th shloka. Om Sri Paramatman Namaha Ata Panchamodya Yaha Karma Sanyasa Yogaha अर्जुन उवाच संन्यासं कर्मणां कृष्णा पुनर्योगं च संससि यच्छ्रेयये तयोरेकम् तन्मे ब्रूहि निश्चितम् श्रीभगवानुवाच संन्यासः कर्मयोगश्च निःश्रेयसकरा उभो तयोस्तु कर्मसन्न्यासा कर्मयोगो विशिष्यते ज्ञेयःस नित्यसन्न्यासी यो नद्वेष्टि न निर्द्वन्द्वो हि महाभावो वन्दात् प्रमुच्यते सांख्ययोगौ पृथक् बाला प्रवदन्ति न पण्डिता एकमप्यास्ति सम्यक् उभयोर्विन्दते फलं यत्सांख्यैः प्राप्यते स्थानम् ತದ್ಯೋರಿ ಗಮ್ಯತೆ ಯೋಗಂಚ್ಯ ಸ ಪಶ್ಯತಿ ಸಂನ್ಯಾಸು ಮಹಾಬಾಹೋ ದುಖಾಪ್ ಮೋಗಯುಕ್ತ ಮುಬ್ರಹ್ಮ ನ ಚಿರೇಣಾಧಿಗೀ ಯೋಗಯುಕ್ತ ವಿಶು ವಿಜಿತ್ಮಿತೆಂದ್ರಿಯೂತೂತ ಕುನ್ನಿ ಲಿಪ್ಯತೆ नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित् पश्यन् शृण्वन् स्पृशन् जिगृहन् अश्नन् गच्छन् स्वपन् स्वशन् प्रलपन् विसृजन् गृह्णन् उन्मिषन्निमिषन्नपि इन्द्रियाणिन्द्रियार्तेषो वर्तन्त इति धारयन् कर्माणि संगं त्यक्त्वा करोति यः यहां स पापेन पद्मत्रीवांबस थैंक यू